अहमस्मि राम संयोगराय सह प्राचार्य संस्कृतम नागार्जुन में संस्कृत महाविद्यालय तरौनी दरभंगा अद्याहं शास्त्री प्रतिष्ठा तृतीय खंडस्य छात्रा छात्रांच पद व्याख्यां पाठयामि। पाठ्य पुस्तकं नाम मालविकाग्निमित्रम्। चतुर्थो अंकः चतुर्थं पद्यं छेदो दंशस्य दाहो वा क्षतिर्वा रक्तमोक्षणम् एतानि दष्ट मात्रा नामायुष्या प्रतिपत्तयः। प्रस्तुत व्याख्य पद्यं कालिदास विरचितस्य मालविकाग्नि मित्र नाटकस्य चतुर्थांकात् उद्धृतम् अस्ति। यज्ञ सूत्रावेष्टित प्रमुखांगुली भयभीतो विदूषकः गौतमः प्रविशति। असौ गदति रक्षतां भवान् अहिना दंसितः अस्मि इति श्रुत्वा दृष्ट्वा च सर्वे दुःखिनो भवन्ति। प्रसंगे अस्मिन् सर्प दंश चिकित्सा विषये परिव्राजिका कथयति यत् दंशस्य दंशनांगस्य छेदः कर्तनम् वा अथवा दाहः प्रज्वालनम् क्षते क्षतस्थानात् रक्तमोक्षणम् फोणित श्रावणम् एतानि इमानि कर्माणि दष्ट मात्राणां सर्प दष्टानां आयुष्या आयुर्रक्षणाय प्रतिपत्तयः उपायाः सन्ति। अनेन पद्येन ज्ञायते यत् तत्कालीन काले चिकित्सा पद्धते विकासः आसीत्। अत्र पथ्यावक्त्र वृतम्। चतुर्थो अंकः पंचमं पद्यम् इष्टाधिगम निमित्तं प्रयोग मेकांत साध्य साध्यमपि वा मत्वा संदिग्धमेव सिद्ध्यै कातरमासंकते हृदयम्। प्रस्तुत व्याख्य पद्यम कालिदास प्रणीतस्य मालविकाग्निमित्र नाटकात् नाटकस्य चतुर्थांकात् उद्धृतम् अस्ति। पद्यस्मिन् इष्ट पदार्थ प्राप्ति कारणं प्रति कथयति। इष्टाधिगम निमित्तं इष्ट पदार्थ प्राप्ति कारणं प्रयोगं उपायं एकांत साध्यं प्रभूत दृढ़ं मत्वा ज्ञात्वा अपि सिद्ध्यै प्राप्यार्थ साधने
साधने कातरम निर्बलम हृदय चेत आसंकते शंकां करोति। यद्यपि राजा स्वीकरोति यत् विदूषकस्योपायः सर्वथा कार्यं साधयति तथापि अस आसंकते यत् अंतिम क्षणे तस्मिन् कार्ये न काचित् विघ्न बाधा भवे। पद्यस्मिन् मनोवैज्ञानिक तथ्योद्घाटनम् अत्र प्रस्तुत प्रशंसालंकारः आर्यावृत्ति आर्याजाति वृतम च स्तः। चतुर्थो अंक षष्ठ पद्यम न हि बुद्धि गुणे नहि सुहृदामर्थ दर्शनम कार्य सिद्धि पथः सूक्ष्मः स्नेहे नाप्युपलभ्यते। व्याख्ये पद्यम कालिदास कृतस्य मालविकाग्नि मित्र नाटकस्य चतुर्थांकात् उद्धृतमस्ति। विदूषकः स्वबुद्ध्या कारागारात् मालविकां बकुलाबलिकां च मोचयित्वा सहर्षम् अग्निमित्रं कथयति यत् सुहृदां प्रियमित्राणां अर्थदर्शनं कार्य सिद्धि रूप प्रयोजन साक्षात्कार बुद्धिगुणे मति कौशले एव न सूक्ष्मः दुर्बोध कार्य सिद्धि पथ प्रयोजन साधनोपाय स्नेहे नापि प्रेम्नापि उपलभ्यते दृश्यते। पद्यस्मिन् मित्रस्य कृते मित्रस्य कार्यस्य चर्चा अस्ति। वस्तुतो विदूषकः राज्ञः अग्निमित्रस्य प्रणयसचिवो अस्ति। असौ मनसा अग्निमित्रस्य कृते सर्वाणि कार्याणि साधयति। समुद्र गृहे नायक नायिकयोर मेलने तस्य महती भूमिका अस्ति। अत्र अप्रस्तुत प्रशंसा अलंकारः पथ्या वक्त्रम् चस्तः। चतुर्थो अंकः सप्तमं पद्यम् पद्यमिवं कालिदास विरचितस्य मालविकाग्नि मित्र नाटकस्य चतुर्थांकात् उद्धृतमस्ति। पद्ये अस्मिन् अग्नि मित्रो मालविकायाः हर्ष विषादयोर विषये कथयति यत् पुण्डरीकस्य कमलस्य सूर्योदये प्रातः काले वा अथवा सूर्यास्त समये सायंकाले या समवस्था या समानावस्था भवति सुवदनाया सुमुख्या
मालविका या वदने मुखे ते संवस्थे तव समान दसे क्षणा एकस्माद् देव मुहूर्ता उढे अधिगते पद्यस्मिन् कालिदासेन नायिकायाः मनोभावस्य चित्रणं कृतम्। अत्र निदर्शनालङ्कारः आर्यावृतं च स्तः।